ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यन्ति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यन्ति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यन्ति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यन्ति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यन्ति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यसुतान्वितः मनुष्यो मत्प्रसादेन भविष्यन्ति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यसुतान्वितः मनुष्यो मत्प्रसादेन भविष्यन्ति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यसुतान्वितः मनुष्यो मत्प्रसादेन भविष्यन्ति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यसुतान्वितः मनुष्यो मत्प्रसादेन भविष्यन्ति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यसुतान्वितः मनुष्यो मत्प्रसादेन भविष्यन्ति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यसुतान्वितः मनुष्यो मत्प्रसादेन भविष्यन्ति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यसुतान्वितः मनुष्यो मत्प्रसादेन भविष्यन्ति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यन्ति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यन्ति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यन्ति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यन्ति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यन्ति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यसुतान्वितः मनुष्यो मत्प्रसादेन भविष्यन्ति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यसुतान्वितः मनुष्यो मत्प्रसादेन भविष्यन्ति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यसुतान्वितः मनुष्यो मत्प्रसादेन भविष्यन्ति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यसुतान्वितः मनुष्यो मत्प्रसादेन भविष्यन्ति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यसुतान्वितः मनुष्यो मत्प्रसादेन भविष्यन्ति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यसुतान्वितः मनुष्यो मत्प्रसादेन भविष्यन्ति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यसुतान्वितः मनुष्यो मत्प्रसादेन भविष्यन्ति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः
मनुष्यो मत्प्रसादेन भविष्यन्ति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यन्ति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यन्ति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यन्ति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यन्ति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यसुतान्वितः मनुष्यो मत्प्रसादेन भविष्यन्ति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यसुतान्वितः मनुष्यो मत्प्रसादेन भविष्यन्ति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यसुतान्वितः मनुष्यो मत्प्रसादेन भविष्यन्ति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यसुतान्वितः मनुष्यो मत्प्रसादेन भविष्यन्ति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यसुतान्वितः मनुष्यो मत्प्रसादेन भविष्यन्ति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यसुतान्वितः मनुष्यो मत्प्रसादेन भविष्यन्ति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यसुतान्वितः मनुष्यो मत्प्रसादेन भविष्यन्ति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यन्ति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यन्ति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यन्ति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यन्ति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यन्ति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यसुतान्वितः मनुष्यो मत्प्रसादेन भविष्यन्ति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यसुतान्वितः मनुष्यो मत्प्रसादेन भविष्यन्ति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यसुतान्वितः मनुष्यो मत्प्रसादेन भविष्यन्ति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यसुतान्वितः मनुष्यो मत्प्रसादेन भविष्यन्ति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यसुतान्वितः मनुष्यो मत्प्रसादेन भविष्यन्ति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यसुतान्वितः मनुष्यो मत्प्रसादेन भविष्यन्ति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यसुतान्वितः मनुष्यो मत्प्रसादेन भविष्यन्ति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यन्ति न संशयः। ॐ
सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यन्ति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यन्ति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यन्ति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यन्ति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यसुतान्वितः मनुष्यो मत्प्रसादेन भविष्यन्ति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यसुतान्वितः मनुष्यो मत्प्रसादेन भविष्यन्ति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यसुतान्वितः मनुष्यो मत्प्रसादेन भविष्यन्ति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यसुतान्वितः मनुष्यो मत्प्रसादेन भविष्यन्ति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यसुतान्वितः मनुष्यो मत्प्रसादेन भविष्यन्ति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यसुतान्वितः मनुष्यो मत्प्रसादेन भविष्यन्ति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यसुतान्वितः मनुष्यो मत्प्रसादेन भविष्यन्ति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यन्ति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यन्ति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यन्ति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यन्ति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यन्ति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यसुतान्वितः मनुष्यो मत्प्रसादेन भविष्यन्ति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यसुतान्वितः मनुष्यो मत्प्रसादेन भविष्यन्ति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यसुतान्वितः मनुष्यो मत्प्रसादेन भविष्यन्ति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यसुतान्वितः मनुष्यो मत्प्रसादेन भविष्यन्ति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यसुतान्वितः मनुष्यो मत्प्रसादेन भविष्यन्ति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यसुतान्वितः मनुष्यो मत्प्रसादेन भविष्यन्ति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यसुतान्वितः मनुष्यो मत्प्रसादेन भविष्यन्ति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यन्ति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः
मनुष्यो मत्प्रसादेन भविष्यन्ति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यन्ति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यन्ति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यन्ति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यसुतान्वितः मनुष्यो मत्प्रसादेन भविष्यन्ति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यसुतान्वितः मनुष्यो मत्प्रसादेन भविष्यन्ति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यसुतान्वितः मनुष्यो मत्प्रसादेन भविष्यन्ति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यसुतान्वितः मनुष्यो मत्प्रसादेन भविष्यन्ति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यसुतान्वितः मनुष्यो मत्प्रसादेन भविष्यन्ति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यसुतान्वितः मनुष्यो मत्प्रसादेन भविष्यन्ति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यसुतान्वितः मनुष्यो मत्प्रसादेन भविष्यन्ति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यन्ति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यन्ति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यन्ति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यन्ति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यन्ति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यसुतान्वितः मनुष्यो मत्प्रसादेन भविष्यन्ति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यसुतान्वितः मनुष्यो मत्प्रसादेन भविष्यन्ति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यसुतान्वितः मनुष्यो मत्प्रसादेन भविष्यन्ति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यसुतान्वितः मनुष्यो मत्प्रसादेन भविष्यन्ति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यसुतान्वितः मनुष्यो मत्प्रसादेन भविष्यन्ति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यसुतान्वितः मनुष्यो मत्प्रसादेन भविष्यन्ति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यसुतान्वितः मनुष्यो मत्प्रसादेन भविष्यन्ति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यन्ति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यन्ति न संशयः।
ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यन्ति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यन्ति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यः सुतान्वितः मनुष्यो मत्प्रसादेन भविष्यन्ति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यसुतान्वितः मनुष्यो मत्प्रसादेन भविष्यन्ति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यसुतान्वितः मनुष्यो मत्प्रसादेन भविष्यन्ति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यसुतान्वितः मनुष्यो मत्प्रसादेन भविष्यन्ति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यसुतान्वितः मनुष्यो मत्प्रसादेन भविष्यन्ति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यसुतान्वितः मनुष्यो मत्प्रसादेन भविष्यन्ति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यसुतान्वितः मनुष्यो मत्प्रसादेन भविष्यन्ति न संशयः। ॐ सर्वबाधा विनिर्मुक्तो धनधान्यसुतान्वितः मनुष्यो मत्प्रसादेन भविष्यन्ति न संशयः।